विद्याभिः रसिकः इत्यत्र सन्धौ कृते किं रूपं शुद्धम्? विद्याभिः रसिकः, विद्याभिरसिकः, विद्याभिरसिकः, विद्याभिर्रसिकः। एकं सूत्रमस्ति, ढ्रलोपे पूर्वस्य दीर्घोऽणः, अतः शुद्धं रूपं विद्याभिरसिकः। हरिः शेते इत्यत्र विसर्गविधायकं सूत्रम्। शर्परे विसर्जनीयः वा शरि, सोपदादौ विसर्जनीयस्य सः वा शरि। विकल्पेन विसर्गस्य विसर्गः एव भवति, सकारः न भवति विकल्पे। नृशब्दस्य संबोधने रूपम्। हे नरः, हे नर, हे नः, हे नृ। ऋकारान्तः नृशब्दः, अतः संबोधने रूपम् हे नः। विश्ववाह शब्दस्य द्वितीया बहुवचने रूपम्। विश्ववाहान्, विश्ववाहः, विश्वौहा, विश्वौहः, विश्वौहः। चर्मणि द्विपिनं हन्ति इत्यत्र केन सप्तमी? सप्तम्यधिकरणे च निमित्तात् कर्मयोगे क्तेस्येन विषयस्य कर्मण्युपसंख्यानं यस्य च भावेन भावलक्षणम्। निमित्तात् कर्मयोगे इत्यनेन चर्मणि इत्यत्र सप्तमी। किं वाक्यं साधु? विप्रं गां प्रति शृणोति, विप्रेण गां प्रति शृणोति, विप्राय गां प्रति शृणोति, विप्रस्य गां प्रति शृणोति। एकं सूत्रमस्ति, प्रत्याङ्भ्यां श्रुवः पूर्वस्य कर्ता इत्यनेन सूत्रेण प्रतिपूर्वक शृणोतेः चतुर्थी विभक्तिः। विप्राय गां प्रति शृणोति। धान्यार्थः इत्यस्य विग्रहः कः? धान्यमर्थः, धान्येनार्थः, धान्याय अर्थः, धान्यस्य अर्थः। तृतीया तत्कृतार्थेन गुणवचनेन इति एकं सूत्रमस्ति। एतेन सूत्रेण अत्र तत्पुरुषसमासः। तृतीया तत्पुरुषः, धान्येन अर्थः इति धान्यार्थः। निश्च प्रचम् इत्यत्र कः समासः? बहुव्रीहिः, द्वन्द्वः, मयूरवयंसकादिः कर्मधारयः। अस्य विग्रहः अस्ति, निश्चितं च प्रचितं च इति। निश्च प्रचम्। मयूरवंशकादिगणकारणात् अत्र मयूरवंशकादिः समासः। काजलम् इत्यस्य विग्रहः कुत्सितं जलं, किं जलम्, ईषत् जलं, शुद्धं जलम्। एकं सूत्रमस्ति, ईषदर्थे। ईषदर्थे कुस्थाने का आदेशः भवति, अतः ईषत् जलम् इति काजलम्। कुलीनः इत्यत्र तद्धितप्रत्ययः कः?
ह प्रत्ययः, घ प्रत्ययः, ख प्रत्ययः, ढ प्रत्ययः। ईन् आदेशः आयनेनीयः इत्यनेन सूत्रेण ख प्रत्ययस्य स्थाने भवति। अतः कुलीनः अत्र ख इति तद्धितप्रत्ययः। सामाजिकः नाम समाजे भवः, समाजे जातः, समाजे तिष्ठति, समाजं रक्षति। शुद्धमुत्तरमस्ति समाजे भवः। षष्ठः इत्यत्र तद्धितप्रत्ययः कः? ठ, ष्ठ, थुक्, थ। एकं सूत्रमस्ति षट् कति कतिपयचतुरां थुक् इत्यनेन थुक् प्रत्ययः। डुभ्री धारणपोषणयोः धातोः लटि लकारे प्रथमपुरुष बहुवचने किं रूपम्? बिभ्रन्ति, बिभ्रन्ति, बिभ्राति, बिभ्रति। जुहोत्यादिगणे अयं धातुः विलसति, अतः तस्मिन् गणे धातूनां रूपाणि बिभ्रति इति बहुवचनान्तं रूपं लटिलकारे प्रथमपुरुषे। जाग्रि निद्राक्षये धातोः प्रथमपुरुष बहुवचने किं रूपम्? जागर्न्ति, जाग्रति, जागरति, जागरन्ति। जाग्रति, जागर्ति इति एकवचने, जागृतः इति द्विवचने, जाग्रति इति बहुवचने। मीमांसा इत्यत्र मूलधातुः कः? मी, मा, मान, माङ्। मान धातुः। मान धातुः विचारे अर्थे वर्तते। ततः स्वार्थे सन् प्रत्ययेन मीमांसा इति शब्दः निष्पद्यते। सर्वे जनाः सुखिनो भवन्तु इत्यस्य भाववाच्ये किं रूपम्? सर्वैः जनाः सुखिभिः भूयन्ताम्, सर्वैः जनैः सुखिनो भूयन्ताम्, सर्वैः जनैः सुखिनो भूयताम्, सर्वैः जनैः सुखिभिः भूयताम्। शुद्धमुत्तरमस्ति सर्वैः जनैः सुखिभिः भूयताम्। मया त्वया च ते पाठ्यन्ते इति वाक्यस्य कर्तृवाच्ये किं रूपम्? अहं त्वं च तान् पाठयावः, अहं त्वां च तान् पाठयामः, अहं त्वं च ते पाठ्यन्ते, अहं त्वं च तान् पाठयामः। शुद्धमुत्तरमस्ति अहं त्वं च तान् पाठयावः। अत्यन्तसंयोगे किं साधु? मासमधीते, मासाय अधीते, मासादधीते, मासस्य अधीते। कालाध्वनोरत्यन्तसंयोगे इति सूत्रेण द्वितीया विभक्तिर् विधीयते, अतः मासम् अधीते। केशव इत्यत्र कस्मिन् अर्थे व इति प्रत्ययः? शैशिकार्थे, अपत्यार्थे, मतुबर्थे, तद्राजार्थे। सूत्रमस्ति केशाद् वो अन्यतरस्याम्। मतुबर्थे मतुप् स्थाने
व प्रत्ययः। अतः शुद्धमुत्तरमस्ति मतुबर्थे। रज्जुशब्दः कस्मिन् लिङ्गे वर्तते? रज्जुशब्दस्य किं लिङ्गम्? रज्जुशब्दः स्त्रीलिङ्गे वर्तते। कः प्रयोगः समुचिततमः? गोभ्यः प्रसूतः, गवा प्रसूतः, गोषु प्रसूतः, गां प्रसूतः। एकं सूत्रमस्ति, स्वामीश्वराधिपतिदायाद साक्षि प्रतिभू प्रसूतैश्च। एतेन सूत्रेण सप्तमी विधीयते। गोषु प्रसूतः। किं वाक्यं साधीयः? दास्या संयच्छते कामुकः, दास्यै संयच्छते कामुकः, दास्याः संयच्छते कामुकः, दासीं संयच्छते कामुकः। वस्तुतः दानार्थके धातौ चतुर्थ्याः विभक्तेः प्रयोगः भवति, परन्तु एकं वार्तिकमस्ति, अशिष्टव्यवहारे दानः प्रयोगे चतुर्थ्यर्थे तृतीया। अतः तृतीया विभक्तिः। दास्या संयच्छते कामुकः। कृताकृतम् इत्यत्र समासः कः? द्वन्द्वसमासः, अव्ययीभावः, कर्मधारयः द्विगुः। कृतं च तद् अकृतं च इति कर्मधारयः कृतेन नय विशिष्टेनानय इति सूत्रेण कर्मधारयः इति समासः। मधुलिः शब्दस्य प्रथमैकवचने किं भूतम्? प्रसिद्धमस्ति मधुलिट् इति। अन्तिमः विकल्पः साधु। यजमानः इत्यत्र कः कृत् प्रत्ययः? शानत्, शानन्, चानम्, आनत्। एकं सूत्रमस्ति, पूङ् यजोः शानन्। यज धातोः शानन् इति प्रत्ययः। शुकसप्ततिः केन विरचिता? कल्हणेन, बिल्हणेन, महिमभट्टेन, चिन्तामणिभट्टेन। शुकसप्ततिः एकः कथाग्रन्थः वर्तते। तत्र एकः शुकः सप्ततिः कथाः तेन शुकेन श्राव्यन्ते। अयं ग्रन्थः चिन्तामणिभट्टेन विरचितः। नूपुरे त्वभिजानामि नित्यं पादाभिवन्दनात्। एतत् वचनं कस्य? रामस्य, हनूमतः, लक्ष्मणस्य, सीतायाः। एतत् प्रसिद्धं वचनमस्ति। यदा सीतायाः आभूषणानि प्रदर्श्य रामः लक्ष्मणं पृच्छति, तदानीं लक्ष्मणस्य एतत् वचनमस्ति, अहम् अन्यानि आभूषणानि न जानामि, पादाभिवन्दनात् केवलं नूपुरे जानामि। अतः लक्ष्मणस्य एतत् वचनमस्ति। रतिविलापः अस्मिन् काव्ये वर्तते। रघुवंशे रघुकुलस्य वर्णनमस्ति। किरातार्जुनीये किरात वेशधारी शिवेन सह तस्य अर्जुनस्य यः संवादः अथवा किरातार्जुनयोः विषये लिखितं महाकाव्यमस्ति। माघे तु शिशुपालस्य कथावर्णनमस्ति। रतिविलापः कुमारसम्भवे वर्तते। कुमारसम्भवं महाकाव्यं कालिदासेन रचितमस्ति। शिवविषयकम् एतद् महाकाव्यमस्ति। रतेः विलापः यदा कामदेवं
भस्मीभूतं करोति शिवः तदानीं रतिविलापः भवति। अतः शुद्धमुत्तरमस्ति कुमारसम्भवे। कुमारसम्भवस्य चतुर्थे सर्गे रतिविलापः विद्यते। भगवद्गीता महाभारतस्य कस्मिन् पर्वणि वर्तते? यदा महाभारतस्य युद्धं प्रवर्तितं तदानीं भीष्मः सेनापतिरूपेण प्रथमः सेनापतिः भीष्मः आसीत्। अतः तेन नाम्ना भीष्मपर्व इति एकस्य पर्वणः नाम विद्यते। तस्मिन्नेव पर्वणि भगवद्गीता वर्तते। भीष्मपर्वणि मन्दायन्ते न खलु सुहृदाम् इति सूक्तिः कुत्र वर्तते? मन्दायन्ते न खलु सुहृदाम् अभ्युपेतार्थकृत्याः इति श्लोकस्य अंशः वर्तते। एषा सूक्तिः मेघदूते विक्रमोर्वशीये ऋतुसंहारे शाकुन्तले वा मेघदूते तत्रापि पूर्वमेघे विलसति एषा सूक्तिः। तस्मिन् विकल्पे सवर्णत्वम् अस्ति। ए ओ अ इ इ उ इ इ इति साधु उत्तरम्। ओषधयः सं वदन्ते सोमेन सह राज्ञा इत्यत्र कः पाठः? विकृतिपाठाः बहवः भवन्ति। 8 विकृतिपाठाः प्रसिद्धाः सन्ति। तत्र प्रत्येकं पदस्य स्पष्टम् उच्चारणं पदपाठरूपेण वर्तते। अत्र तस्यैव पदपाठस्य निदर्शनमस्ति। ओषधयः सं वदन्ते। अतः अत्र पदपाठः वर्तते। शिक्षा वेदांगस्य मुख्यः प्रतिपाद्यविषयः कः अस्ति? शिक्षा एकं वेदांगमस्ति। वेदस्य एकम् अङ्गमस्ति शिक्षा। तत्र प्रतिपाद्यविषयः कः? कालनिर्धारणं करोति शिक्षा, प्रक्रियाद्वारा शब्दसिद्धिं करोति शिक्षा, उच्चारणं शिक्षयति शिक्षा, निर्वचनं करोति शिक्षा। शिक्षा वेदांगरूपेण या शिक्षा वर्तते तस्याः मुख्यप्रतिपाद्यविषयः अस्ति उच्चारणम्। प्रसन्नराघवस्य रचयिता कः? भोजदेवः, भासः, बाणभट्टः, जयदेवः। जयदेवः गीतगोविन्दकारः जयदेवः एव प्रसन्नराघवस्यापि रचयिता वर्तते, चन्द्रालोकस्यापि रचयिता वर्तते। अनुबन्धचतुष्टये नास्ति। किं नास्ति अनुबन्धचतुष्टये? प्रयोजनं, मङ्गलाचरणम्, अधिकारी, विषयः। विषयाधिकारी सम्बन्धप्रयोजनानि इति अनुबन्धचतुष्टये भवन्ति। अतः मङ्गलाचरणम् अनुबन्धचतुष्टये नास्ति। कस्य वेदस्य ऋत्विक् अध्वर्युः इति उच्यते? ऋग्वेदस्य तु होता, अथर्ववेदस्य ब्रह्मा, सामवेदस्य उद्गाता। अतः यजुर्वेदस्य अध्वर्युः इति ऋत्विक वर्तते। प्रस्थानत्रयमिति गणे नास्ति। वेदान्तदर्शनेन सम्बद्धमस्ति प्रस्थानत्रयम्। तत्र गीता, उपनिषदः, ब्रह्मसूत्रमिति प्रस्थानत्रये गण्यन्ते। श्रीमद्भागवतपुराणं प्रस्थानत्रये नास्ति। दैवायत्तं कुले जन्म मदायत्तं तु पौरुषम् इत्युक्तिः कस्य?
अर्जुनस्य, कर्णस्य, श्रीकृष्णस्य, दुर्योधनस्य। वेणीसंहारस्य श्लोकांशः एषः वर्तते। सूतो वा सूतपुत्रो वा यो वा को वा भवाम्यहम् इति प्रथमा पंक्तिः वर्तते। द्वितीया पंक्तिः तु समक्षं वर्तते। दैवायत्तं कुले जन्म वदायत्तं तु पौरुषम् इति सूतपुत्रेण ख्यातः राधेयः कानीनः कर्णः भवति। एषा उक्तिः कर्णस्य वर्तते। यमनसभलागः इति कस्य छन्दसः गणनिर्देशः? मन्दाक्रान्ता, मालिनी, प्रहर्षिणी, शिखरिणी। रसैरुद्रैश्छिन्ना यमनसभलागः शिखरिणी। शिखरिणी छन्दसः एतत् लक्षणमस्ति, अतः शिखरिणी छन्दसः गणनिर्देशनम् एतत् यमनसभलागः। काकोलूकीयं कुत्र प्रसिद्धं? कादम्बर्यां पञ्चतन्त्रे औलूक्यदर्शने हितोपदेशे। काकोलूकीयं पञ्चतन्त्रे वर्तते। पञ्चतन्त्रस्य तृतीयं यत् तन्त्रं वर्तते तद् अस्ति काकोलूकीयम्। आस्रवः, संवरः, निर्जरः इत्यादि रूपेण पदार्थानां मौलिकविमर्शः अस्ति। कुत्र अस्ति? चार्वाकदर्शने, जैनदर्शने, योगदर्शने, मीमांसादर्शने। आस्रवः, संवरः, निर्जरः इत्यादि रूपेण पदार्थानां मौलिकविमर्शः जैनदर्शने वर्तते। वस्तुतः कर्मसिद्धान्तस्य एते स्तम्भाः भवन्ति। आस्रवः, संवरः, निर्जरः इत्यादि। वितरति गुरुप्राज्ञे विद्यां यथैव तथा जडे इति पद्यभागः कुत्र अस्ति? शाकुन्तले, मुद्रा राक्षसे, प्रसन्न राघवे, उत्तररामचरिते। बहु प्रसिद्धा एषा उक्तिः उत्तररामचरिते वर्तते। द्वितीयाङ्के उत्तररामचरिते वितरति गुरुप्राज्ञे विद्यां यथैव तथा। आचार्यः लगधः केन शास्त्रेण विशेषतः सम्बद्धः आसीत्? शिक्षाशास्त्रेण, धर्मशास्त्रेण, ज्योतिषशास्त्रेण, व्याकरणशास्त्रेण। वेदाङ्गज्योतिषस्य प्रणेता प्रवर्तकः आसीत् लगधाचार्यः, अतः ज्योतिषशास्त्रेण सम्बद्धः वर्तते। नारायणपण्डितस्य प्रसिद्धा कृतिः का? सर्वे जानन्ति, हितोपदेशः नारायणपण्डितस्य प्रसिद्धः कृतिः वर्तते। अनर्घराघवं कः रचयामास? जयदेवः, मुरारिः, धनपालः, दिन्नागः। प्रसन्नराघवस्य रचयिता तु जयदेवः, गीतगोविन्दकारः आसीत्। अनर्घराघवम् इति मुरारेः रचना वर्तते। मुरारिः। यस्योभयं साधु स शिक्षकाणां धुरि प्रतिष्ठापयितव्य एव इत्युक्तिः कुत्रोपलभ्यते? कः उत्तमः शिक्षकः? एतस्य वर्णनं, प्रतिपादनं क्रियते एतस्मिन् श्लोके, श्लोकांशे। कालिदासस्य अयं श्लोकः प्रसिद्धः अस्ति। मालविकाग्निमित्रे एतद् विलसति। पूर्णः श्लोकः इत्थमस्ति। श्लिष्टा क्रिया कस्यचिदात्मसंस्था संक्रान्तिरन्यस्य विशेषयुक्ता यस्योभयं साधु सशिक्षकाणां धुरी प्रतिष्ठापयितव्य एव। अतः कालिदासरचिते मालविकाग्निमित्रे एषा उक्तिः मिलति। शृङ्गारप्रकाशः कस्य रचना? शृङ्गारप्रकाशः
वामनस्य, भोजराजस्य, जयदेवस्य, गोवर्धनस्य। शृङ्गारप्रकाशः भोजराजस्य प्रसिद्धा रचना वर्तते। साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः इत्यादि पद्यांशः कुत्र अस्ति? प्रसिद्धोऽयं श्लोकः भर्तृहरिविरचिते नीतिशतके वर्तते। विक्रमाङ्कदेवचरितमिति काव्यस्य रचयिता कः? कल्हणः, शिवस्वामी, कैयटः, विल्हणः। विक्रमाङ्कदेवचरितं प्रसिद्धा रचना विल्हणः अस्याः रचयिता वर्तते। दशावताराणां स्तुतिः कस्मिन् काव्ये लभ्यते? गीतगोविन्दे, विक्रमोर्वशीये, ऋतुसंहारे, हरविजये। हरविजयं 50 सर्गात्मकं महाकाव्यं वर्तते। कवि रत्नाकरः अस्य हरविजयस्य रचनाकारः। अत्र शिवविषयिणी चर्चा मिलति। ऋतुसंहारः काव्यग्रन्थः कालिदासस्य प्रथमा कृतिः मन्यते। तत्र प्रत्येकं ऋतौ कीदृशम् आचरणीयम् इत्यादिकं वर्णितमस्ति। विक्रमोर्वशीये तु पुरुरवा उर्वशी चरितयोः वर्णनं वर्तते। गीतगोविन्दं जयदेवस्य कृतिः मुख्यरूपेण कृष्णम् एव विषयीकरोति, परन्तु कृष्णस्य एव अवताराणां वर्णनं तत्र वर्तते। दशावताराणां स्तुतिः गीतगोविन्दस्य आरम्भे एव वर्तते। गीतगोविन्दे दशावताराणां स्तुतिः वर्तते। धन्यवादः। जयतु संस्कृतं, जयतु।